భుజగసనం పద్మనాభం సురేశం విశ్వాకారం గగనసదృశం మేఘర్ణం శుభాంగం లక్ష్మీకాంతం కమలనయనం యోగి హృద్యానగమ్యం వందే విష్ణుం భవభయహరం సర్వలోకైకనాదం నేడు క్షీరాబ్ది ద్వాదశిని పురస్కరించుకుని ఆ శ్రీమన్నారాయణునికి ప్రీతిపాత్రమైన విష్ణు సహస్రనామ స్తోత్రాన్ని పఠించేందుకు వేదికపై సిద్ధంగా ఉన్నారు గాయత్రి బృందం ఈ సాయం సంధ్యా వేళ ఆ శ్రీమన్నారాయణుని స్మరిస్తూ మీరందరూ కూడా విష్ణు సహస్రనామ స్తోత్ర పారాయణ చేయవలసిందిగా కోరుతున్నాం పారాయణను ప్రారంభించవలసిందిగా మనవి హరి ఓ విశ్వస్మై నమ విశ్వం విష్ణువశత్కారో भूतभव्यभवत्प्रभुः भूतकृद्भूतमृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदा नेता प्रधानपुरुषेश्वरः नारसिंहवपुश्रीमान् केशवः पुरुषोत्तमः सर्व शर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो प्रभवः प्रभुरीश्वरः

लोयिताक्षौ प्रसरः प्रभूतश्रिकगुद्रामा पवित्रं मङ्गलम् परम् ईशानप्रार्दप्राणो ज्येष्ठ श्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधा ्रमः अनुत्तमो दुरादर्शः कृताज्ञा कृतिरात्मवान् सुरेशरणम् शर्म ईश्वरेधा प्रजाभवः अज संवत्सरो जालः प्रथयः सर्वदर्शनः हेयात्मा सर्वयोगं श्रुतः सुब सुमनासश्च समतः संहितः समः अमोघ पुण्डरीकाक्षो Good yeah. job.

ोदरणीधरः साधु प्रसन्नात्मा विश्व विश्व जन्नुर्नारायणोदरः असङ्ख्येयो प्रमेयात्मा विशिष्टकृच्यः सिद्धसङ्कल्पसिद्धिदसिद्धिसाधनः

i

रोहितो मार्गो हेतुर्दमोदरः सह महीधरो महाबायो वेदमानविधासनः उद्भवत्रो मनो देव श्रीगर्भपरमेश्वरः करणं कारणं कर्ता विकता मनो व्यवसाय व्यवस्थान संस्थानस पुष्टसुमेक्षणः रामो विरामो विरतो मार्गो नेयो वीरशक्तिमतां श्रेष्ठो धर्मो दो दन्त वैकुण्ठ प्रशप्राणप्राणदप्रणवप्रदुःकोज्ञो व्यातो वायुरदुः

ो मृत सोम पुरु पुरुषो दाशा न सात्वताम् पतिः जीवो साक्षी मुकुन्दो मितविक्रमः अम्बो निधिन्तात्मा महो धनिशयोकः महाश्य स्वाभाव्यो जितामित्र प्रभो निजः सामगसा वा निर्वाणं वेशनं सन्न्यासदृशमश्शान्तो सा नमस्छा निष्ठा शान्तिपरायणम् दशष्टा कुमुदः कुवलेशयः गोहिर्योगोपतिर्गोप्ताक्षो वृष वृषप्रियः

भूषणो भूतेर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः ततः प्रद्युन्नोमितविक्रमः शौरिशूरीश्वरः अमुकात्मा तिलोकेशः केशवक्के विहा हरिः काम दृद्धाशुशिषुर्ो धन ब्रह्मण्यो ब्रह्म हृद्र ब्रह्म ब्रह्म विवर्धन ब्रह्म्युमो ब्रह्मी ब्रह्मण्यो महाब्रह्मो प्रियो महासो महाम चतुर्मयज्वा महायज्ञो महाहविः सर्वस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनायः वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्ता सद्भूति सत्परायणः शूरसेनो यदुःश्रेष्ठ सन्निवास सुयामुरः भूता वासो वासुदेवः सर्वासु निलयो नलः दर्पदो दर्पदो धृतो दुर्दरोधा पराजितः विश्वमूर्तिर्महामूर्तिर्दीर्तमूर्तिर्हुटिमान् अनेक मूर्तिरव्यक्तश्च माधवो भक्तवः सलः माधवो हे माङ्गो वराङ्गश्चन्दनाङ्गलीतमः शून्यो घृता कीरचलश्चलः अमानीमान गो मान्यो लोकस्वामी पिरोकद्रत लो सुमेधा जो मेधा जोदन्यस सत्यमेधा धरा धरह इजो भूषो युधिधरस सर्वशस्त्रब्रुतांबरहा प्रग्रहो निग्रहो व्यद्रो नैकशुंभो गदागजहा चेचतुरां तिचेचतुरमाहुः चेचतुर योहर चेचतुरगति चतुरात्मा चतुर्मा वश समावर्तो निवृत्तात्मा सुयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुर्वासो दुरहारिः गो वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः

सुरथसिद्धुजिशत्रुपाश्वन्ध्रनिषूदनः सहस्राचि सप्त जिह्वस् सप्तैदा सप्त वाहनः अमूर्तिरन गोचिञ्चो भयकृद्भयनाशनः बृहत् कृषस्थूलो महान् ृत स्वास्य प्रातं शो वंश योगी योगीश सर्वकामदः नः श्यामस् सुपर्णो वायुवाहनः नूतनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियमो यमः सत्त्वं सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियालोः प्रियकृत्प्रीतिवर्धनः विहाय स गति ज्योतिर् सुरुचिर्हुत भुग्भुः रविरोचन सूर्य सवितार अनन्तो हुत बुभोक्ता सुखदोरैकजोग्रदः अनिर्विण्णः सदा हर्षी सनातनतमः स्वस्ति धृ स्वस्ति ध स्वस्ति स्वस्ति दक्षिणः रौद्र कुण्डली चक्री विक्रम योजितशासनः शब्दातिगः शब्दशः शिशिरश्चरिकरः अक्रूर पेशरो दक्षो दक्षिणाक्षं विद्वमो बीत पुण्यश्रवणकीर्तनः उत्तारणो दुःश्रुतिः पुण्यो दुःस्वप्ननाशनः सन्तो जीवनपर्यवस्थितः अनन्तरूपो नन्तश्री जितमन्युद्भयापहः चतुरष्ट्रो विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन भीमो भीमपराक्रमः आधारलीलयो धाता पुष्पः स प्रजातः सत्पथाचार प्राणद प्रणव पृथुः प्रमाणं प्राणनिलय प्राणभृत्प्राणजीवनः त्वविदेकात्मा जन्मृत्युजरातिगः भूर्भुवस्वस्तरुस्तार सविता प्रपिताह यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृत्यज्ञे यज्ञभुव्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्य गुह्य मन्न मन्नाद मन्ना एव च

वनमाली गदीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर् वासुदेवोभिरक्षतु वनमाली गदीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर् वासुदेवोभिरक्षतु वनमालि गदीशाङ्गी క్షీరాబ్ది ద్వాదశిని పురస్కరించుకుని విష్ణు సహస్రనామ పారాయణ గావించినటువంటి గాయత్రి బృందానికి ధన్యవాదాలు తెలియజేసుకుంటున్నాం ఈశ్వర సాన్నిధ్యం పొందడానికి సంగీతాన్ని సాధనంగా చేసుకొని